ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಮೃಗಶಿರ ಮಾಸದಲ್ಲಿ ಶ್ರೀ ವಿಷ್ಣು ದೇವರನ್ನು ಆರಾಧಿಸಿದ್ರೆ ಉತ್ತಮ. ಬುಧವಾರ ಶ್ರೀ ವಿಷ್ಣು ದೇವರನ್ನು ಆರಾಧಿಸುವ ದಿನವಾದದ್ರಿಂದ ಇವತ್ತು ನಾವು ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ನರಸಿಂಹಾವತಾರದ ಮೂರು ಸುಲಭ ಮತ್ತು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರಗಳನ್ನು ಶ್ರೀ ನರಸಿಂಹ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಅಸಾಧ್ಯ ಅನ್ನಿಸುವ ಕಾರ್ಯವೂ ಸಹ ಸಾಧ್ಯವಾಗ್ತದೆ. ದುಷ್ಟಶಕ್ತಿಗಳು ಹತ್ತಿರ ಕೂಡ ಬರುವುದಿಲ್ಲ. ಜೀವನದಲ್ಲಿ ಭದ್ರತೆ ಇರ್ತದೆ, ಧನ ಪ್ರಾಪ್ತಿ ಆಗ್ತದೆ ಮತ್ತು ಬುದ್ಧಿ ಶುದ್ಧವಾಗ್ತದೆ. ಈ ಮಂತ್ರದಲ್ಲಿ ನರಸಿಂಹದೇವರನ್ನು ಶಿಂಶುಮಾರ ಅಂತ ಕರೆದಿದ್ದಾರೆ. ಶಿಂಶುಮಾರ ಅಂದ್ರೆ ಚೇಳು. ಶ್ರೀ ವಿಷ್ಣು ದೇವರು ಚೇಳಿನ ಅವತಾರವನ್ನು ತೆಗೆದುಕೊಂಡಿದ್ದಾರೆ. ಈ ಅವತಾರದ ಬಗ್ಗೆ ತುಂಬಾ ಕಡಿಮೆ ಜನರಿಗೆ ಗೊತ್ತಿರುವುದು. ಮಾಘ ಮಾಸದ ಶುಕ್ಲ ಪಕ್ಷದ ದ್ವಾದಶಿಯಂದು ಶಿಂಶುಮಾರ ಜಯಂತಿಯನ್ನು ಕೂಡ ಆಚರಿಸಲಾಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಸಂಚಯ ಎಂದರೇನು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಒಟ್ಟುಗೂಡಿಸುವುದು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಎನ್ ಮನ್ಮ. ಮನ್ಮ ಅವರೇ, ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಮೃಗಶಿರ ಮಾಸದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರನ್ನು ಯಾವ ರೂಪದಲ್ಲಿ ಆರಾಧಿಸಲಾಗುತ್ತದೆ? ಎ ಕೇಶವ ರೂಪದಲ್ಲಿ, ಬಿ ಮಾಧವ ರೂಪದಲ್ಲಿ, ಸಿ ಜನಾರ್ದನ ರೂಪದಲ್ಲಿ, ಡಿ ಗೋಪಾಲ ರೂಪದಲ್ಲಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶಿಂಶುಮಾರ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶಿಂಶುಮಾರಾಯ ನಮಃ" ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಓಂ ಸರ್ವಕರ್ತೃಕಾಯ ನಮಃ. ಓಂ ಶಿಂಶುಮಾರಾಯ ನಮಃ. ಓಂ ಮಹಾಭದ್ರಾಯ ನಮಃ. ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः। ॐ सर्वकर्त्रकाय नमः। ॐ शिंशुमाराय नमः। ॐ महाभद्राय नमः।